श्री गुरुभ्यो नमः हरि ओम। श्रीमद् भागवतम कैंटो 8 विथड्रॉयल ऑफ द कॉस्मिक क्रिएशंस चैप्टर 21 बलि महाराजा अरेस्टेड बाय द लॉर्ड। शुक उवाच सत्यं समीक्ष्याब्ज भवो नखेन्दुभिर्हतस्वदामद्युतिरावृतोऽव्यगात् मरीचिमिश्रारुषयो बृहद्व्रताः सनन्दनाद्या नरदेव योगिनः भेदोपवेदा नियमायमान्विधास् तर्केतिहासांग पुराण संहिता ये चापरे योग समीरधीपित ज्ञानाग्निनारंदित कर्म कल्मषा बबंधिरे यत्स्मरणानुभावतः स्वायंभुवं दामगता अकर्मकम् अतान् ग्रये प्रोन्नमिथाय विष्णोर् उपाहरत् पद्मभवोर्हणोदकम् समर्च्य भक्त्याव्यगृणाच्युचिश्रव यन्नाविपङ्के रुह संभव स्वयम् धातुकमण्डलुजलं तदुरुक्रमस्य पादावने जन पवित्रतया नरेन्द्र स्वर्धोन्यभोन्नवसि सा पतती निमार्ष्टि लोकत्रयं भगवतो विशदेव कीर्तिः ब्रह्मादयो लोकनाथाः स्वनाताय समादृताः सानुघा भलिमा जह्रुः संक्षिप्तात्म विभूतये तोयै समर्हणै स्रग्भिर् दिव्यगन्धानुलेपनैः धूपैर्धीपै सुरभिभिर् लाजाक्षतफलाङ्कुरैः स्थवनैर्जयशब्दैश्च तद्वीर्यमहिमाङ्कितैः नृत्यबाधित्रगीतैश्च शङ्खधुन्दुभिनिस्वनैः झाम्बवान् रुक्षराजस्तु भेरीशब्दैर्मनोजवः विजयं धिक्षु सर्वासु महोत्सवमघोषयत् महीं सर्वं हृतां दृष्ट्वा त्रिपदव्याजयाज्ञया ऊचुस्वभर्तुरसुरा धीक्षितस्यात्यमर्षिताः न वायं ब्रह्म बन्धुर्विष्णुर्मायाविनाम्बरः द्विजरूपप्रतिच्छन्नो देवकार्यं चिकीर्षति अनेन याचमानेन शत्रुणा वटुरूपिणा सर्वस्वं नो हृतं भर्तुर्न्यस्तदण्डस्य बर्हिः सत्यव्रतस्य सततं धीक्षितस्य विशेषतः नानृतं भाषितुं शक्यम् ब्रह्मण्यस्य दयावतः तस्माद् अस्य वदो धर्मो भर्तुशुश्रूषणं च नः इत्यायुधानि जग्रुर्बलेरनुचरासुराः हे सर्वे वामनं हन्तुं शूलपट्टिशपाणयः अनिच्छन्तो बले राजन्
प्राद्रवं जातमन्यवः थान अभिद्रवतो दृष्ट्वा दितिजानीपकान् नृप प्रहस्यानुचरा विष्णोः प्रत्यषेदन् उदायुधाः नन्दस्सुनन्दोतजयो विजय प्रबलो बलः कुमुदकुमुदाक्षश्च विष्पक्सेन पतत्रिराट जयन्तश्रुतदेवश्च पुष्पदन्तोत सात्वतः सर्वे नाघायुत प्राणाश् चमूं ते जघ्नुरासुरीं हन्यमानान् स्वकान् दृष्ट्वा पुरुषानुचरैर्बलिः वारयाम् आस संरब्धान् काव्यशापम् अनुस्मरन् हे विप्रचित्ते हे राहो हे ने मे श्रूयतां वचः मा युद्यत निवर्तत्वं ननः कालोऽयमर्थकृते यः प्रभुः सर्वभूतानां सुखदुःखोपपत्तये तं नातिवर्तितुं दैत्याः पौरुषैरीश्वरपुमान् यो नो भवाय प्राग् आसीद् अभवाय धिवौकसाम् स एव भगवान् अद्य वर्तते तद्विपर्ययम् बलेन सचिवैर्बुद्ध्या दुर्गैर्मन्त्रौषधादिभिः सामाधिभिरुपायैश्च कालं नात्येति वै जनः भवद्भिर्निर्जिता ह्येते बहुशोऽनुचरा हरेः धैवेनर्धैस्त एवाद्य युधि जित्वा न धन्तिनः एतान् वयं विजेष्यामो यदि दैवं प्रसीदति तस्मात् कालं प्रतीक्षत्वं यो नोर्तत्वाय कल्पते श्रीशुक उवाच पत्युर्निगदितं श्रुत्वा दैत्यदानवयूतपाः रसां निर्विविशो राजन् विष्णुपार्षदताडिताः अततार्क्ष्यसुतो ज्ञात्वा विराट् प्रभुचिकीर्षितं बबन्धवारुणैः पाशैर्बलिं सूत्येह निक्रतौ हाहाकारो महान् आसीद् रोदस्यो सर्वतो दिशं निगृह्यमाणे सुरपतौ विष्णुना प्रभविष्णुना तं बद्धं वारुणै पाशैर्भगवान् आह वामनः नष्टश्रियं स्थिरप्रज्ञम् उदारयशसं नृप पदानि त्रीणि दत्तानि भूमेर्मह्यं त्वया सुर द्वाभ्यां क्रान्ता मही सर्वा तृतीयम् उपकल्पय यावत्तपद्यसौ भोभिर्यावत् इन्दुसहोडुभिः यावद्वर्षति पर्जन्यस्तावती भूर्इयं तव पथैकेन मया क्रान्तो भूर्लोककं दिशस्तनोः स्वर्लोकस्थे द्वितीयेन पश्यतस्ते स्वमात्मना प्रतिश्रुतम् अदातुस्ते निरये वास इष्यते विषत्वं निरयं तस्माद् गुरुणा चानुमोदितः वृता मनोरथस्तस्य धूरस्वर्गपतत्यदः
प्रतिश्रुतस्यादानेन योर्दिनं विप्रलम्बते विप्रलब्धो ददामीति त्वयाहं चाड्यमानिना तद्व्यलीकफलं भुङ्क्ष्व निरयं कतिचित् समाः हरिः ॐ तत्सत्।